जय गुरु जी, शुक्राना गुरु जी। सारी संगत को जय गुरु जी। ओम नमः शिवाय, शिव जी सदा सहाय। ओम नमः शिवाय, गुरु जी सदा सहाय। शिव पुराण श्री कोटि रुद्र संहिता का 35वां अध्याय। शिव सहस्त्र नाम स्तोत्र। ऋषियों ने पूछा, हे सूत जी, भगवान श्री हरि विष्णु ने जिन सहस्त्र नाम स्तोत्रों द्वारा त्रिलोकीनाथ भगवान शिव को प्रसन्न किया था और जिसके प्रभाव स्वरूप उन्हें सुदर्शन चक्र प्रदान किया, उनका महात्म्य हमें सुनाइए। ऋषियों के प्रश्नों का उत्तर देते हुए सूत जी बोले, हे ऋषिगणों, त्रिलोकीनाथ कल्याणकारी भक्त वत्सल भगवान शिव को प्रसन्न करने वाले शिव जी के सहस्त्र नाम मैं आपको सुनाता हूँ। शिव, हर, मृडा, रुद्र, पुष्कर, पुष्पलोचना, अर्थिगम्य, सदाचारः, शर्वः, शंभु, महेश्वर, चंद्रापीडः, चंद्रमौली, विश्वम, विश्वम्भरेश्वर, वेदांत सारसंदो, कपाली, नील लोहित, ध्यानाधर, अपरिच्छेद, गौरीभर्ता, गणेश्वर, अष्टमूर्ति, विश्वमूर्ति, त्रिवर्ग स्वर्ग साधनः, ज्ञानगम्य, दृढ़प्रज्ञ, देवदेवः, त्रिलोचनः, वामदेवः, महादेवः, पटु, परिवृढः, दृढ़, विश्वरूप, विरूपाक्षः, वागीशः, शुचिसत्तमः, सर्वप्रमाण संवादी, वृषांक, वृषवाहनः, ईशः, पिनाकी, खट्वांगी, चित्रवेशः, चिरंतनः, तमोहरः, महायोगी, गोप्ता, ब्रह्मा, धूर्जटी, कालकालः, कृतिवासः, सुभगः, प्राणवात्मकः, उनग्रह, पुरुषः, जुष्यः, दुर्वासः, पुरशासनः, दिव्यायुधः, स्कंदगुरु, परमेष्टि, परात्परः, अनादि मध्य निधनः, गिरीशः, गिरिजाधवः, कुबेरबन्धु, श्रीकंठ, लोकवर्णोत्तमः, मृदु, समाधिवेद्यः, कोदण्डी, नीलकंठ, परश्वधि, विशालाक्षः, मृगव्याधः, सुरेशः, सूर्यतापनः, धर्मधाम, क्षमाक्षेत्रं, भगवान्, भगनेत्रभित्, उग्रः, पशुपति, तार्क्ष्यः, प्रियभक्तः, परमतपः, दाता, दयाकरः, दक्षः, कपर्दी, कामशासनः, शमशाननिलयः, सूक्ष्मः, शमशानस्थः, महेश्वरः, लोककर्ता, मृगपति, महाकर्ता, महौषधि, उत्तरः, गोपति, गोपत्ता, ज्ञानगम्यः, पुरातनः, नीति, सुनीति, शुद्धात्मा, सोमः, सोमरतः, सुखी, सोमपः, अमृतपः, सौम्य, महातेजः, महाद्युति, तेजोमयः, अमृतमयः, अनन्मयः, सुधापति, अजातशत्रु, अलोकः, संभाव्यः, हव्यवाहनः, लोककरः, वेदकरः, सूत्रकारः, सन्तानः, महर्षि कपिलाचार्यः, विश्वदीप्ति, त्रिलोचनः, पिनाकपाणि, भूदेवः, स्वस्तिदः, स्वस्तिकृतः, सुधि, धात्रिधामः, धामकरः, स्वर्गः, स्वर्गोचरः, ब्रह्मस्कृत, विश्वसृक, सर्गः, कर्णिकारप्रियः, कवि, शाकः, विशाखः, गोशाकः, शिव, भिषगनुत्तमः, गङ्गाप्लवोदकः, भव्यः, पुष्कलः, स्थपति, स्थिरः, विजितात्मा, विद्यात्मा, भूतवाहनसारथि, सगण, गणकाय, सुकीर्ति, छिन्न संशयः, कामदेवः, कामपालः, भस्मोदधूलित विग्रह, भस्मप्रिय, भस्मशायी, कामी, कान्तः, कृतागमः, समावर्तः, अनिवृत्तात्मा। धर्मपुञ्जः सदाशिवः अकल्मषः चतुर्बाहुः दुरावासः दुरासदः दुर्लभः दुर्गमः दुर्गः सर्वायुध विशारदः अध्यात्मयोगनिलयः सन्ततु तन्तुवर्धनः शुभाङ्गः लोकसारङ्गः जगदीशः जनार्दनः भस्मशुद्धिकरः मेरुः ओजस्वी शुद्धविग्रहः असाध्यः साधुसाध्यः भृत्यमर्कट रूपधृकः हिरण्यरेतः पौराणः रिपुजीवरः बली महाहृदयः महागर्तः सिद्धवृन्दार वन्दितः व्याघ्र चर्माम्बरः व्याली महाभूतः महानिधि अमृताश अमृतवपु पाञ्चजन्य प्रभञ्जन पंचम विष्टि तत्स्वः परिजातः परावरः सुलभः सुव्रतः शूरः ब्रह्मवेदनिधि वर्णाश्रम गुरु वर्णि शत्रुजित शत्रुतापनः आश्रमः शम्पनः श्यामः ज्ञानवान् अचलेश्वरः प्रमाणभूतः दुर्गे सम्पूर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराशि गुणाकरः सत्य सत्यपरः अधीनः धर्मांगः धर्मसाधनः अनंतदृष्टि आनंदः दंडः दामिता दम अभिवाद्य महामाये विश्वकर्म विशारदः वितरागः विनीतात्मा तपस्वी भूतवानः उन्मत्तेश्वः प्रच्छन्नः जितकामः अजितप्रियः कल्याण प्रकृति कल्पः सर्वलोक प्रजापति तरस्वी तारकः धीमान प्रधानः प्रभु अव्ययः लोकपालः अंतर्हितात्मा कल्पादिः कल्मेक्षणः वेदशास्त्रार्थतत्त्वज्ञः अनियमः नियतमाश्रयः चन्द्रः सूर्यः शनि केतु वरांगः विद्रुमच्छवि भक्तिवश्यः परब्रह्मः मृगबाणापर्ण अनगः अद्रि अद्र्यालय कान्तः परमात्मः जगद्गुरु सर्वकर्मालयः तुष्टः मंगल्य मंगलावृत्त महातप दीर्घातप विष्टः स्थविरो ध्रुवः अह संवत्सरः व्याप्तिः संवत्सरकरः मंत्रप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेतः महाबालः योगी योग्यः महातेजः सिद्धि सर्वादि अग्रह वसु वसुमना सत्य सर्वपापहरोहर सुकीर्तिशोभनः श्रीमान वेदांग वेदविन्मुनि ब्राजिष्णु भोजनमः भोक्ता लोकनाथ दुराधरा अमृतः शाश्वतः शान्तः बाणहस्तः प्रतापवान् कमण्डलुधरः धन्वी अवाग्मनसगोचरः अन्तिद्रियो महामाये सर्वावासः चतुष्पथः कालयोगी महानादः महोत्साहो महाबलः महाबुद्धि महावीर्य भूतचारी पुरंदरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युति अनिर्देश्य वपु श्रीमान सर्वाचार्य मनोगति बहुश्रुतः अमहामाये नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोदूतिधरः जनकः सर्वशासनः नृत्यप्रिय नृत्य नृत्य प्रकाशतम प्रकाशकः स्पष्टाक्षरः बुद्धः मन्त्रः समानः सारसम्प्लवः युगादि कृद्युगावर्त गम्भीरः वृक्षवाहनः इष्टः अविशिष्ट। शिष्टेष्ट सुलभ सारशोधन तीर्थरूप तीर्थनाम तीर्थदृश्य तीर्थद अम्पानिधि अधिष्ठानं दुर्जय जयाकाल्वितः प्रतिष्ठित प्रमाणज्ञः हिरण्यकवचः हरि विमोचनः सुरगण विदेशः हिन्दुसंश्रयः बालरूपः अबलोन्मत्तः अविकर्तः गहना गुह करणं कारणं कर्ता सर्वबन्धि विमोचनः व्यवसाय व्यवस्थानः स्थानदः जगदादिज गुरुदः ललितः अभेदः भावात्मात्मनि संस्थितः वीरेश्वर वीरभद्रः वीरासनविधि विराट वीरचूड़ामणि वेत्ता चिदानंद नदीधरः आज्ञाधारः त्रिशूली पिविष्टः शिवालयः वालखिल्य महाचापः तिग्मांशु बधिरः खग अभिरामः सुशर्णः सुब्रह्मण्य सुधापति मघवान् कौशिकः गोमान् विरामः सर्वसाधनः ललाटाक्षः विश्वदेह सारः संसारचक्रभृता अमोघदण्डः मध्यस्थः हिरण्यः ब्रह्मवर्चसी परमार्थः परोमायी शम्बरः व्याघ्रलोचनः रुचि विरचि स्वरबन्धु वाचस्पति अहर्पति रवि विरोचनः स्कन्दः शास्तः वैवस्वतो यमः युक्तिरुणकीर्ति सानुरागः पनरञ्जः कैलासाधिपति कान्तः सविता रविलोचनः विद्वत्तम वीतभय विश्वभर्ता अनिवारितः नित्यः नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवः विश्वसः ध्येय दुःस्वप्रनाशनः उत्तारणः दुष्कृतिः विज्ञ दुसह अभव अनादि भूर्भुवो लक्ष्मी किरीटी त्रिदशाधिपः विश्वगोप्तः विश्वकर्ता सुवीरः रुचिरागन्ध जननः जनजन्मादि प्रीतिमान नीतिमान घुव वसिष्ठ कश्यपः भानु भीमः भीमपराक्रमः प्रणव सत्पथाचारः महाकोशः महाधन जन्माधिपः महादेवः सकलागम पारगः तत्त्वं तत्त्वित् एकात्मा विभु विश्वभूषण ऋषि ब्राह्मण ऐश्वर्य जन्म मृत्यु जरातिगः पंच यज्ञ समुत्पत्ति विश्वेश्वः विमलोदयः आत्मयोनि अनागन्तः वत्सल भक्तलोकधृका गायत्री वल्लभः प्रांशु विश्वासः प्रभाकरः शिशु गिरिरथः सम्राट सुषेणः सुरशत्रुः अमोघरिष्टनेमि कुमुदः विगतज्वरः स्वयं ज्योतिष्ण ज्योति आत्मज्योति अचञ्चलः पिङ्गलः कपिलश्मश्रु भालनेत्रः त्रयितनु ज्ञानसङ्कदो महानीति विश्वोपत्ति उपलव भगो विवस्वानादित्यः योगपारः दिवस्पति कल्याणगुणनामा पापः पुण्यदर्शन उदारकीर्ति उद्योगी सद्योगी सदस्नम्यः नक्षत्रमाली नाकेशः स्वादिष्ठान पदाश्यः पवित्रपापहारी मणिपुरः नभोगति हृत्पुण्डरीकमासीनः शुक्रः शान्तः वृषाकपि। उष्णः गृहपति कृष्णः समर्थ अनर्थनाशनः अधर्मशत्रु अज्ञे पुरुहूतः पुरुश्रुतः ब्रह्मगर्भः बृहद्गर्भः धर्मधेनु धनागमः जगदितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतः ध्वनि अरागः नयनाध्यक्षः विश्वामित्रः धनेश्वरः ब्रह्मज्योति वसुधामा महाज्योतिर्नुतमः मातामह मातारिश्वा अभस्वान् नागहार्द्रिकः पुलस्त्यः पुलः अगस्त्यः जातुकर्ण्यः पराशरः निरावरणनिर्वारः वैरञ्चः विष्टश्रवः आत्मभू अनिरुद्धः अत्रि ज्ञानमूर्ति महायशा लोकवीराग्रणी वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णु अचलः रोचिष्णु विक्रमोन्नतः आयुशब्दपति वेगी प्लवनः शिखिसारथि असंसृष्टः अतिथि शक्रप्रमाथि पादपासनः वसुश्रवा हव्यवाह प्रतप्तः विश्वभोजनः जप्यः जरादिश्मनः लोहितात्मा तनुन्पात बृहदश्व नभ्यो योनि सुप्रिकः तमिस्त्रः निदागस्पनः मेघः स्वक्षः परपुरञ्जय सुखानिलः सुनिष्पन्न सुरभि शिशिरात्मकः वसन्तो माधवः ग्रीष्मः नभस्यः बीजवाहन अङ्गिरा गुरु आत्रेयः विमलः विश्ववाहन पावन सुमर्ति विद्वानः त्रैविद्य वरवाहन मनोवृद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः जन्मदग्धिनि जमदग्नि बलनिधि विगालः विश्वगाल्वः अघोरः अनुत्तर यज्ञश्रेष्ठ निःश्रेयस्प्रदः शैलः गगनकुन्दाभः दानवारी अरिन्दमः रजनीजनकश्चारु निश्चले लोकशल्पधृकः चतुर्वेदः चतुर्भावः चतुरक्षतुरप्रिया अमनाय सम्माननाय तीर्थ देव शिवालय ब्रह्मरूपः महारूपः सर्वरूपराचर न्याय निर्मयको न्याय न्यायगम्य निरञ्जन सहस्रमुद्रः देवेन्द्रः सर्वशस्त्र प्रभञ्जन मुण्डः विरूपः विक्रान्तः दण्डिदान्तः गुणोत्तमः पिङ्गलाक्ष जनाध्यक्षः नीलग्रीवः निरामय सुहस्त्रबाहु सर्वेशः शरण्यः सर्वलोकधृकः पद्मासनः परमज्योति पारम्पर्य फलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः परावरज्ञः वरदः वरेण्यः महास्वनः देवासुरगुरुदेवः देवासुर नमस्कृतः देवासुर महामित्रः देवासुर महेश्वरः देवासुरेश्वरः दिव्यः देवासुर महाश्रयः देवदेवमः अञ्चित्य देवदेवात्सम्भवः सद्योनि असुरव्याघ्रः देवसिंह दिवाकरः विबुधाग्रज श्रेष्ठः सर्वदेवतोमतः शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गः नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरः अनन्तः नग्नवर्धरः शुचि लिंगाध्यक्षः सुराध्यक्षः। योगाध्यक्षः युगावः स्वधर्म स्वगर्तः स्वर्गस्वरः स्वरमयस्वनः बाधाध्यक्षः बीजकर्ता धर्म विधर्म संभवः दम्भः अलोभः अर्थ विच्छम्भु सर्वभूतमेश्वरः शमशानलीयः त्र्यक्षः सेतु अप्रतिमाकृति लोकोत्तर स्फुटालोकः त्र्यम्बकः नागभूषणः शमशानलिन्यः त्र्यक्षः सेतु अप्रतिमाकृति लोकोत्तर स्फुटालोकः त्र्यम्बकः नागभूषणः अंधकारी मुखद्वेषी विष्णुकंधर अतनः हिन्दोषः अध्यगुण दक्षारी पुष्दन्तभित् धूर्जटी खण्डपरशु स्कलो निष्कल अनघः अकालः सकलाधारः पाण्डुराभः मृडो नटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सामज्ञप्रिय अकुरः पुण्यकीर्ति अनामय मनोजव तीर्थकर जटिलः जीवितेश्वरः जीवितात्करः नित्यः वसुरेतः वसुप्रदः सद्गति संस्कृति सिद्धि सज्जाति खलकण्टकः कलाधरः महाकालभूतः सत्यपरायणः लोकलावण्यकर्ता लोकोत्तरः सुखालयः चन्द्रसजीवनाशास्ता लोकगुण महाधिप लोकबन्धुलोकनाथः कृत्यज्ञः कीर्तिभूषणः अनपायोक्षरः कान्तः सर्वशस्त्रभृन्तावरः तेजोमयो द्युतिधरः लोकानामग्रणी अनु शुचिस्मितः प्रसन्नात्मा दुर्जय दुर्तिक्रमः ज्योतिर्मय जगन्नाथः निराकारः जलेश्वरः तुम्बवीना महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्धि अधोक्षजः अव्यक्तलक्षणो देवः महाव्यक्तः विशाम्पतिः वर्षशीलः वरगुणः सारः मानधनः भयः ब्रह्म विष्णु प्रजापालः हंसः हंसगति वय वेधा विधाता धाता सृष्टा हर्ता चतुर्मुखः कैलास शिखरावासी सर्ववासी दागति हिरण्यगर्भ दुहिर्ण भूतपालः भूपति सद्योगी योगविद्योगी वरदः ब्राह्मणप्रियः देवप्रियो देवनाथः देवज्ञः देवचिन्तकः विषमाक्षः विशालाक्षः वृषदो वृक्षवर्धन निर्मम निरङ्कारः निर्मोहः निरुपद्रवः दर्पः दर्पदः दृप्तः सर्वर्तुपरिवर्तकः सहस्रजित् सहस्राक्षी स्निग्ध प्रकृतिदक्षिणः भूतभव्य भवनाथः प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकारैक पण्डितः निष्कण्टकः कृतानन्द निर्व्याजो राजमर्दन सत्ववानः सात्विक सत्यकीर्ति स्नेहकृतागम अकम्पित गुणग्राही नैकात्मा नैक कर्मकृत सुप्रीतः सुमुखः सूक्ष्मः सुकरः दक्षिणानिलः स्कन्धधरः धुर्यः प्रकटः प्रतिवर्धनः अपराजितः सर्वस्वः गोविन्दः वाहनः अधृतः स्वधृतः सिद्धः पूतमूर्ति यशोधना वारा श्रृंग धृक् शृङ्गी बलवान् एकनायकः श्रुतिप्रकाशः श्रुतिमान एकबन्धु अनेककृत श्रितवत्सल शिवारम्भः शान्तवृद्धः सम यशः भूषयः भूषणः भूति। वृत्कृत भूतभावन अकम्पः भक्तिकायः कालः नीललोहितः सत्यव्रतः महात्यागी नित्यशान्तिपरायणः परार्थवृत्तिवर्धः विरक्तः विशारदः शुभद शुभकर्ता शुभनामः शुभ स्वयं अनर्थित अगुणः साक्षी अकृता कनकप्रभ स्वभावभद्रः मध्यस्थः शत्रुघ्न विघ्ननाशन शिखंडी कवची शूली जटी मुंडी च कुंडली अमृत्यु सर्वदृक्सिंह तेजोराशिर्म महामणि असंख्येयो प्रमेयात्मा वीर्यवान वीर्यकोविदः वैद्य वियोगात्मा परावर मुनीश्वरः अनुतमो दुराधर्षः मधुरप्रियदर्शनः सुरेशः शरणम सर्वः शब्दब्रह्म सन्तागति कालपक्षः कालकालः कंकर्णीकृत वासुकी महेशवासः महीभर्ता निष्कलङ्क विषमखलः मणिस्तरणी धन्य सिद्धिदा सिद्धिसाधन विश्वितः संवर्तः स्तुत्यतः व्यूढोरस्कः महाभुज सर्वयोनि निरान्तकः नारायणप्रिय निर्लेप निष्प्रपाञ्चमः निर्व्यंग व्यंगनाशनः स्तव्य स्तवप्रिय स्तोता व्यासमूर्ति निरंकुशः निर्वद्यम्योपाय विद्याराशि रसप्रिय प्रशांत बुद्धि अक्षुण्णः संग्रही नित्यसुंदर वैयाग्रधूर्य दात्रीश शाकल्य शर्वरीपति परमार्थः गुरुदत्तः सूरी आश्रितत्स्वल सोमः रसज्ञः रसदः सर्वस्वावलंबनः। सूत जी बोले, हे मुनियों, इसी प्रकार श्री हरि विष्णु ने प्रतिदिन सहस्त्र नामों का पाठ करके भगवान शिव की स्तुति एवं पूजन कर उनके लिंग पर प्रत्येक नाम पर कमल का पुष्प चढ़ाया। संगत जी, यहीं पर शिव पुराण श्री कोटि रुद्र संहिता का 35वां अध्याय समाप्त होता है। जय गुरु जी, शुक्राना गुरु जी।